नापलोनु लाल वालेनु क्षेमहि देवहितं जदायुः शतमिन्नु शरदो हन्ति देवा यत्र नचक्रा जरसं तनूनां पुत्रासो यत्र वितर भवन्ति मानो मध्यादिरिकदायुर्गन्धो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता सविता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षकं शान्तिः पृथिवी शान्तिरावः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि यद यतः समीहसे ततो न वयं कुरु शन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः गणानन्त्वा गणपतिगं हवामहे प्रियानन्त्वा प्रियपतिगं हवामहे निधिनन्त्वा निधिपतिगं हवामहे वसो मम अहमजानि गर्वधमाधमजासि गर्वधमायम्बे अम्बिकें बालिके नमानयति कशन ससस्वकः सुभद्रिकां काम्बीलवासिनीम् ॐ सुमकशेकदन्तश्च कपिलो गजकर्णकालम्बोदरश्च विकटो विघ्ननाशो विनायका धूम्रकेतुर्गणाध्यक्ष बालचन्द्रो गजानन द्वादशैतानि नामानि या पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं